इन्द्र उवाच नमस्ते महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तु ते नमस्ते गरुडारूढा डोलासुरभयङ्करि सर्वपापहरे देवी महालक्ष्मी नमोस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवि महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देविमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवि महालक्ष्मी नमोस्तु ते आद्यन्तरहिते देवि आदिशक्तिमहेश्वरी योगज्ञे योगसम्भूते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारौद्रे महाभक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणि परमेशि जगन्मातः महालक्ष्मी नमोस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्ते जगन्मातः महालक्ष्मीनमोऽस्तु ते महालक्ष्म्यष्टकं स्तोत्रं यः पठेद्भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालं यः पटे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा